अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी विश्व पर्यावरण दिवसावसरे अद्य नवदिल्ल्यां कुर्यात् वृक्षारोपणम्। 200 संख्याकेभ्यः विद्युत् सञ्चालित बस् यानेभ्यः प्रदर्शयेत् असौ हरितध्वजामपि। न्यायाधीशं यशवंत वर्मा इत्येतं विरुध्य महाभियोगः कर्तुं शक्यः। प्रशासनं राजनीतिकसहमतिम् अवाप्तुमस्ति प्रयासरतम्। प्रावृट् सत्रात् पूर्वं संसदीयः कार्यमन्त्री किरेन रिजिजुः एतां सूचनां ख्यापितवान्। डोनाल्ड ट्रम्प इत्यसौ पुतिन इत्येतेन सह दूरभाषपरं विस्तृत संवादम् अकरोत्। रशिया देशस्य युद्धविमानेषु जातस्य आक्रमणस्य विषये जाता चर्चा। पुतिन इत्यसौ प्रत्याक्रमणस्य कृतवान् वार्तां। रशिया यूक्रेन देशयोः मिथः तावत् सम्प्रति शान्तेः सम्भावना नास्ति। देशे 27,200 मार्च मासस्य प्रथमदिनाङ्कात् चरणद्वये भविष्यति जनगणना। जातिजनगणना अपि एतत्क्रमे भविष्यति। लद्दाख, जम्मू कश्मीर, हिमाचलप्रदेशोत्तराखण्ड इत्यत्र 26,200 अक्टूबर मासे तावत् भविष्यति जनगणना। अथ श्रीराम जन्मभूमि मन्दिरे अद्य भवेत् श्रीराम राजसभायाः विधानपूर्वकं प्राणप्रतिष्ठापनम्। शताधिकैकसंख्याकैः आचार्यैः सम्पन्नं भवेत् अनुष्ठानम् एतत्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य विश्व पर्यावरण दिवसस्य अवसरे नवदिल्ल्यां भगवान् महावीर वनस्थली पार्क इत्यत्र वृक्षारोपणं विधाय पर्यावरण संरक्षण विषये भारतस्य प्रतिबद्धतां प्रकटयेत्। प्रधानमन्त्री एकः वृक्षः मातुः नाम्नि इत्येतदभियानम् आधृत्य अद्य वटपादपस्य रोपणं कुर्यात्। वृक्षारोपणरूपम् एतदभियानम् अरावली पर्वतशृङ्खलां पुनरपि हरितां विधातुं सहयोगं समाचरेत् इति अवधातव्यम्। सहैव 200 संख्याकेभ्यः विद्युत् सञ्चालित बस् यानेभ्यः अपि असौ तत्र हरितध्वजं प्रदर्शयेत्। संसदः प्रावृट् सत्रस्य दिनाङ्कोद्घोषणं जातमस्ति। संसदीय कार्यमन्त्री किरेन रिजिजुः संसूचितवान् यत् जुलै मासस्य 21 दिनाङ्कात् ऑगस्ट मासस्य 12 दिनाङ्कं यावत् संसदः प्रावृट् सत्रम् आयोक्ष्यते। प्रायः मासत्रयस्य अनन्तरं संसदः उभयोः सदनयोः प्रावृट् सत्रसमारम्भः जुलै मासस्य 21 दिनाङ्के भविष्यति। अवधानयोग्यं यत् संसदः अर्थसङ्कल्पसत्रम् ऐषमः जनवरी मासस्य 31 दिनाङ्के समारब्धमासीत्। तत्क्रमे च उभे अपि सदने एप्रिल् मासस्य 4 दिनाङ्के अनिश्चितकालार्थं स्थगिते आस्ताम्। किरेन रिजिजुः संसूचितवान् यत् प्रशासनं सदने संसदः नियमावल्याः अनुसारं कस्मिंश्चित् अपि महत्त्वपूर्णविषये चर्चां कर्तुं सर्वथा सन्नद्धमस्ति। मॉनसून सेशन का तिथि हमने तय किया है। हम राष्ट्रपति जी को प्रपोजल भेजेंगे समन करने के लिए। 21 जुलाई से 12 अगस्त तक मॉनसून सेशन को चलाने का हमने डेट तय किया है। और हम ये भी कहना चाहते हैं कि कुछ लोग स्पेशल सेशन के बारे में बात करते हैं, तो इसमें ऐसा है, हर सेशन स्पेशल ही होता है। दिल्ली स्थितस्य उच्चन्यायालयस्य न्यायमूर्तिं यशवंत वर्मा इत्येतं विरुध्य महाभियोगप्रस्तावे किरेन रिजिजुः उक्तवान् यत् न्यायमूर्तेः यशवन्तवर्मणः विरोधे महाभियोगः कर्तुं शक्यः, यतः न्यायपालिकायां भ्रष्टाचारविषयकं गभीरं वादप्रकरणमेतदस्ति। अत्र कथमपि कुत्सिता राजनीतिः तावत् नैव विधेया। कोई भी सुप्रीम कोर्ट और हाई कोर्ट का जज को अगर इम्पीच करना है तो वो पार्लियामेंट ही कर सकता है। इसलिए जस्टिस यशवंत वर्मा का मैटर सरकार के संज्ञान में आया है। तो हम चाहते हैं कि इसमें कोई दलगत राजनीति के नज़रिए से नहीं देखे।
मेजर पॉलिटिकल पार्टी के नेताओं से मेरा संपर्क शुरू किया है और हमने ये भी कहा है कि जो जुडिशरी में करप्शन का मामला है ये देश के लिए बहुत गंभीर मामला है। इसमें कोई पॉलिटिकल पार्टी जो अपना अपना एक व्यू लेने का आवश्यकता नहीं है। हम सब मिल करके एक कलेक्टिव व्यू लेकर के चर्चा करके फिर जो इम्पीचमेंट होना है पार्लियामेंट ही कर सकता है, तो इसमें एकजुट एक आवाज़ में हम करें, इसका प्रक्रिया हमने शुरू कर दिया है। श्रीराम जन्मभूमि मंदिरे राम राजसभायाः प्राण प्रतिष्ठापरम् अनुष्ठानम् अद्य सम्पूर्णं भवेत्। एतस्मिन् विशेषावसरे मुख्यमंत्री योगी आदित्यनाथः तत्र उपस्थितः स्यात्। श्रीराम मन्दिरस्य प्रथमे तले श्रीराम राजसभा मूर्तिभिः सह अन्यविग्रहाणां प्राणप्रतिष्ठायै अनुष्ठानं दिनद्वयात् प्रवर्तमानमस्ति। अद्य तावत् मन्दिरप्राङ्गणे विशेषपूजनम् आरार्तिक्यम् अनुष्ठानान्तर्गतम् आयोज्येत। श्रीराम मंदिर प्रांगणे 21 संख्याकेषु लघुमन्दिरेषु देवानां च मूर्तयः स्थापिताः सन्ति। प्रथमे दिने तावत् अनुष्ठानं प्रातः 6:30 पञ्चाङ्गगतपूजनेन समारब्धमासीत्। द्वितीये दिने देवपूजनम्, अन्नाधिवासः, यज्ञः, देवस्नानं, प्रसादस्नानं, शिखरस्नानादिकं च सम्पन्नम् अभवत्। भारत ऑस्ट्रेलिया देशयोः राजनयगत सम्बन्धानां पञ्चवर्षपूर्त्यवसरे राजधान्यां नवदिल्ल्याम् उभयोः देशयोः रक्षामन्त्रिणोः महत्त्वपूर्णम् उपवेशनम् अभवत्। रक्षामन्त्री राजनाथ सिंहः उक्तवान् यत् भारत ऑस्ट्रेलिया देशाभ्यां द्विपक्षस्तरीय रक्षासम्बन्धेषु महत्त्वपूर्णा उपलब्धिः समर्जिता। सहैव राजनाथ सिंहः ऑस्ट्रेलिया देशीयं स्वीय समकक्षं पश्चिमवर्तिभागे भारतस्य समक्षमागतं समाह्वानमपि विज्ञापितवान्। एतेन सहैव असौ ऑस्ट्रेलिया देशस्य रक्षामन्त्रिणं रिचर्ड माल्स् इत्येतं तदीयोत्कृष्टविजयार्थं शुभकामनाभिः सभाजितवान्। ऑस्ट्रेलिया देशस्य रक्षामन्त्री रिचर्ड माल्स् इत्यसौ आतङ्कवादस्य विरोधे भारतेन सह मिलित्वा कार्याचरणरूपां प्रतिबद्धतां पुनः ख्यापितवान्। अथ पहलगाम आतङ्क्याक्रमणघटनाम् आलक्ष्य शोकमपि अभिव्यक्तवान्। असौ एतदपि उक्तवान् यत् आतङ्कवादं विरुध्य ऑस्ट्रेलिया देशः भारतेन सह अस्ति इति। इतः पूर्वं तावत् भारतयात्रायां नवदिल्लीम् आगताय ऑस्ट्रेलिया देशस्य रक्षामन्त्रिणे उपप्रधानमन्त्रिणे च रिचर्ड माल्स् इत्येतस्मै औपचारिकं गार्ड ऑफ ऑनर इत्येतत् सम्माननं प्रदत्तम्। रक्षामन्त्री राजनाथ सिंहः च तदीयम् आधिकारिकं स्वागतमपि विहितवान्। ततः रक्षामन्त्रिणोः उपवेशनात् पूर्वं रिचर्ड माल्स् इत्यसौ दिल्लीस्थितं राष्ट्रिययुद्धस्मारकं गतवान्। स्मारकं च प्राप्य असौ हुतिङ्गतेभ्यः श्रद्धाञ्जलिमपि समर्पितवान्। जम्मूकश्मीरस्य वासिनः वर्षदशकद्वयस्य अनन्तरं चिनाब सेतुम् आप्नुयुः। प्रधानमन्त्री नरेन्द्र मोदी जून मासे के 6 दिनाङ्के अर्थात् श्वः नवनिर्मितं चिनाब सेतुम् उद्घाटयिष्यति। चिनाब रेल मार्गगतः सेतुः आभियान्त्रिक्याः अनुपमम् उदाहरणमस्ति। विभिन्नपक्षेभ्यः एषः अतिविशिष्टः च कथ्यमानः अस्ति। विश्वस्य सर्वतः उन्नतः रेल मार्गगतः सेतुः चिनाबनद्याम् 69,300 मीटर् मितः उन्नतः निर्मितः अस्ति। एषः हि पेरिस् नगरस्थितात् एफिल् टावर् इत्येतस्मात् 35 मीटर् मितः उन्नतः। जम्मूकश्मीरस्य रियासी जनपदे बक्कल अथ कौरी इत्यनयोः क्षेत्रयोः मितः निर्मितः चन्द्राकारसेतुः नदीतलात् 68,1100 फीट् मितः ऊर्ध्वः अस्ति। एषः च कटरातः बनिहालक्षेत्रं यावत् महत्त्वपूर्णं सम्पर्कं साधयेत्। पूर्वोत्तर दिग्वर्तिषु राज्येषु विशेषतः असम सिक्किम मणिपुर मिजोरमेषु तु जलविप्लवमयी स्थितिः सततम् आलक्ष्यमाणा। असमराज्ये आपत्प्रबन्धन प्राधिकरणेन विहितस्य आकलनस्य अनुसारं 21 जनपदानां 69 राजस्वयुतक्षेत्रेषु 15 जलप्लवकारणात् सन्त्रस्ताः सन्ति। एतस्मिन् वर्षे अधुना यावत् तत्र प्रायशः 6.5 लक्षाधिकाः जनाः जलप्लवप्रभाविताः। प्रतिवेदनानुसारं प्रायः 15,000 हेक्टेयर मिता कृषिभूमिः सम्प्रति जलमग्ना अस्ति। असमराज्यस्य आपदाप्रबन्धनप्राधिकरणेन एतदपि सूचितं यत् दुष्प्रभावितक्षेत्रेषु साहाय्योद्धारकार्याणि अनुष्ठीयमानानि सन्ति। जनपदप्रशासनानि तत्रत्यानि सहायतां दातुं निरन्तरं कार्यं विधातुं तत्पराणि। केन्द्रीयः पूर्वोत्तरक्षेत्रीय विकास संचारमन्त्री ज्योतिरादित्य एम सिंधिया इत्यसौ जल विप्लव पीडितेभ्यः पूर्वोत्तर दिग्वर्तिभ्यः राज्येभ्यः केन्द्रप्रशासनपक्षतः सर्वविध सहायतायाः आश्वासनं दत्तवान्।
ज्योतिरादित्येन वैयक्तिकरूपेण सिक्किमासमराज्ययोः मुख्यमन्त्रिभ्यां मणिपुरस्य राज्यपालेन च सह समग्रस्थितेः समीक्षां विधाय केन्द्रप्रशासनस्य यथासम्भवं साहाय्यं समेभ्यः विज्ञापितम्। सिक्किमस्य मुख्यमन्त्रिणा प्रेमसिंह तमांग इत्येतेन सह दूरभाषगतं वार्तालापं विधाय केन्द्रीयमन्त्री पूर्वोत्तरदिग्वर्तिराज्यानां सुस्थितिम् अभिलक्ष्य केन्द्रप्रशासनस्य प्रतिबद्धतां पुनः प्रकाशितवान्। ज्योतिरादित्येन सबलं ख्यापितं यत् एतस्मिन् आह्वानात्मके समये सिक्किमराज्यस्य जनानां सहायतार्थं वयं दृढप्रतिबद्धाः स्मः। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ रशियादेशस्य राष्ट्रपतिना पुतिन इत्येतेन सह दूरभाषपरां विस्तृतां वार्ताम् अकरोत्। रशियादेशस्य युद्धविमानेषु जातस्य आक्रमणस्य चर्चा तावत् उभाभ्यां कृता। पुतिन इत्यसौ च तत्र प्रत्याक्रमणपरां वार्तां विहितवान्। रशिया यूक्रेन देशयोः मिथः सम्प्रति तावत् शान्तेः सम्भावना कथमपि नास्ति इति अवधेययोग्यम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।